ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्मात् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने प्रथमस्य अध्यायस्य पञ्चनवतितमः श्लोकः। किंच न तावद्योग एवास्ति शरीरेणात्मनः सदा विषयैर्दूरतो नास्ति स्वर्गादौ स्यात् कथं सुखम्। किंच इति आत्मज्ञानिनः कर्मासंभवे कारणान्तरमुच्यते। अन्योपि हेतुः प्रदर्श्यते। तत्किमिति चेत् आत्मनस्तावत् शरीरेण अपि योगः सदा न अस्ति एव। आत्मनः शरीरेणापि योगः नास्ति, सम्बन्धः नास्ति। यदि शरीरेणापि सम्बन्धः नास्ति तर्हि विषयैः सह आत्मनः सम्बन्धः कथं भवितुमर्हति। तदेवोच्यते विषयैः योगः तु दूरतः न अस्ति एव। दूरतः इत्युक्ते अतिशयेन न अस्त्येव। यदि शरीरेण सह एव आत्मनः सम्बन्धो नास्ति तर्हि तद्वारा सम्बध्यमानैः विषयैः सह आत्मनः सम्बन्धः कथं भवितुमर्हति। न भवितुमर्हत्येव। दूरत एव अपास्तो भवति आत्मनः विषयैः सह सम्बन्धः। तस्मात् यः एवं जानाति मम शरीरेणापि वास्तवः सम्बन्धो नास्तीति यः विद्वान् जानाति तस्य मम विषयैः सह सम्बन्धोऽपि नास्तीति अवश्यं सः जानात्येव। एवं सति सः विषयप्राप्त्यर्थं विषयान् उद्दिश्य विषयभोगार्थं कथं कर्म कर्तुमर्हति। तस्य कर्म न सम्भवत्येव इत्यभिप्रायः। तस्मात् स्वर्गादौ सुखं कथं स्यात्। ज्ञानिनः स्वर्गादौ सुखं कथं स्यात् इत्युक्ते स्वर्गादिविषयेषु
सुखम उद्दिश्य ज्ञानी कथं प्रवर्तेत इति पृच्छ्यते। तत्र व्याख्यानं भोगसाधनैः सम्बन्धासम्भवादपि आत्मनः अहं प्रत्ययालम्बनेन शरीरेणापि न सम्बन्धः। अहं प्रत्ययानालम्बनैः पुनः विषयैः शब्दादिभिः अतिशयेन नास्ति सम्बन्धः। अतः कथम् अस्य सम्बन्धाय प्रवृत्तिः स्यादिति आह किञ्चेति। भोगसाधनैः, भोगसाधनम् इत्युक्ते सूक्ष्मशरीरम्। सूक्ष्मशरीरं भोगसाधनमित्युच्यते, स्थूलशरीरं भोगायतनम् इत्युच्यते। एतत् तत्त्वबोधे एव वर्तते। सूक्ष्मशरीरं सुखदुःखादिभोगसाधनं, स्थूलशरीरं सुखदुःखादिभोगायतनम् इत्युच्यते। अत्र आत्मनः स्थूलशरीरेण सह सम्बन्धः कथं नास्ति इत्येतत् तत्र हेतुः भोगसाधनैः सम्बन्धासम्भवात्। भोगसाधनैः इन्द्रियादिभिः आत्मनः सम्बन्धो नास्ति। तस्मात् आत्मनः अहं प्रत्ययालम्बनेन शरीरेणापि न सम्बन्धः। अहं प्रत्ययालम्बनेन इत्युक्ते अहं प्रत्ययविषयेण यत् शरीरम् अज्ञानिभिः अहम् इत्यभिमन्यते, तेन अहं प्रत्ययस्य आलम्बनभूतेन, अहं प्रत्ययस्य विषयभूतेन शरीरेण सह आत्मनः सम्बन्धो न भवति। आदौ भोगसाधनभूतेन सूक्ष्मशरीरेण आत्मनः सम्बन्धो नास्ति। यदि सूक्ष्मशरीरेण सम्बन्धो नास्ति तर्हि तद्द्वारा सम्बध्यमानेन स्थूलशरीरेणापि आत्मनः सम्बन्धो न भवितुमर्हति। अहं प्रत्ययालम्बनैः पुनर्विषयैः शब्दादिभिः अतिशयेन नास्ति सम्बन्धः। अहं प्रत्यय अनालम्बनैः, अहं प्रत्यय अनालम्बनैः पुनर्विषयैः शब्दादिभिः अतिशयेन नास्ति सम्बन्धः। यदा अहं प्रत्ययालम्बनैः शरीरादिभिरेव आत्मनः सम्बन्धो नास्ति तर्हि अहं प्रत्यय अनालम्बनभूतैः यत्र अस्माभिः अहम् इति न अभिमन्यते तादृशैः शब्दादिभिर्विषयैः सह आत्मनः सम्बन्धः अतिशयेन एव नास्ति। अतः कथमस्य सम्बन्धाय प्रवृत्तिः स्यात्। एवं सति अस्य ज्ञानिनः विषयैः सह सम्बन्धार्थं मया विषयैः सह सम्बन्धः प्रापणीयः इत्यनेनाभिप्रायेण कस्यचित् ज्ञानिनः प्रवृत्तिः कथं स्यात्। एवं चेत् ज्ञानिनः प्रवृत्तिः कर्मसु प्रवृत्तिः न संभवति इत्यभिप्रायः। एतत् न केवलम् अस्माकं मते अपि तु कर्मठानां पूर्वमीमांसकानां मते अपि ज्ञानिनः कर्मसु प्रवृत्तिः न संभवति।
तदेवात्र पूर्वमभिहितमासीत्। न केवलम् अस्माकं मते किन्तु भवतां मतेऽपि येषां मते देहांतर संबंधी देहादिभ्यः विलक्षणः देहांतर संबंधी आत्मा येषां मते अभ्युपगम्यते तेषां मते अपि ज्ञानिनः कर्म न संभवति इत्येतदुक्तम् एतावत्पर्यन्तम्। अग्रिमः श्लोकः यस्मादन्यथा नोपपद्यते नराभिमानिनं तस्मात् कारकाद्यात्मदर्शिनं मंत्र आहोररीकृत्य कुर्वन्निति न निर्द्वयम्। पूर्वपक्षिण पूर्वमुक्तमासीत् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः इति श्रुतिः सर्वेषामपि यावज्जीवं कर्म प्रतिपादयति। तस्मात् ज्ञानिना अपि कर्म अनुष्ठेयम् इति पूर्वपक्षिणा पूर्वमभिहितमासीत्। तदिदानीं प्रत्याख्यायते। वस्तुतः तस्यैव प्रत्याख्यानम् एतावत्पर्यन्तं दृष्टम्। तस्य उपसंहारः इदानीं क्रियते। यस्मादन्यथा नोपपद्यते, यस्मात् अन्यथा, अन्यथा इत्युक्ते अज्ञानं विना आत्मनः कर्म नोपपद्यते। अज्ञानपूर्वकमेव सर्वमपि कर्म उपपद्यते। अन्यथा अज्ञानं विना कर्म न उपपद्यते। तस्मात् मंत्रः, मंत्रः इत्युक्ते कुर्वन्नेवेह कर्माणि इति मंत्रः निर्दिश्यते। कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः इति मंत्रः कारकाद्यात्मदर्शिनं तदभिमानिनं उररीकृत्य, नराभिमानिनं उररीकृत्य, कारकाद्यात्मदर्शिनं नराभिमानिनं उररीकृत्य कुर्वन् इति आहा। विरामः। कारकाद्यात्मदर्शिनं यः नराभिमानी, तत्र मंत्रेऽपि नरे इति वर्तते। एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे इत्यस्ति खलु। तदेवोच्यते नराभिमानिनम् उद्दिश्य इति। नरमात्राभिमानिनम् उद्दिश्य अहं मनुष्यः, अहं ब्राह्मणः, अहं क्षत्रियः इति येषाम् अभिमानो वर्तते तेषां कारकाद्यात्मदर्शित्वमपि वर्तते। इत्युक्ते अहं कर्ता, अहम् इदं करोमि इति कारकादिषु आत्मत्वं पश्यति, कर्तृत्वादिषु कारकेषु सत्यत्वं पश्यति। तस्य द्वैते सत्यत्वबुद्धिर्वर्तते इति कृत्वा कारकेषु सत्यत्वबुद्धिर्वर्तते। कारकाणि सर्वाण्यपि मिथ्या इति बुद्धिः तस्य नास्ति। तादृशं नराभिमानिनम् उररीकृत्य उद्दिश्य कुर्वन् इति आहा।
कुर्वन्नेवेह कर्माणि जिजीविषेत् इति आह। न निर्द्वयम् उररीकृत्य कर्म आह। निर्द्वयम् इत्युक्ते ज्ञानिनं ज्ञानी वस्तुतः निर्द्वयो भवति। अहमेव अद्वयं ब्रह्म, अहम् एव एकमेवाद्वितीयं ब्रह्म इति तस्य ज्ञानं वर्तते। तादृशं ज्ञानिनम् उररीकृत्य श्रुतिः कर्म न आह। व्याख्यानम् एवं कर्तृन्वयाधिकारान्वयभोक्तृन्वयानाम् आत्मनः परमार्थतः असंभवात् अनाद्यविद्यावशात् देहेन्द्रियादौ अहं ममेति मिथ्याभिमानवत एव कर्माधिकारः मंत्रेण प्रदर्श्यते इति फलितम् इत्याह यस्मादित्यादिना। एवं पूर्वोक्तरीत्या कर्तृन्वय अधिकारान्वय भोक्तृन्वयम् आत्मनः परमार्थतः असंभवात्। अन्वयानां कर्तृन्वय अधिकारान्वय भोक्तृन्वयानां कर्तृन्वयः इत्युक्ते कर्तृत्वसम्बन्धः। आत्मनि वस्तुतः कर्तृत्वं न भवितुमर्हति, भोक्तृन्वयोऽपि न भवितुमर्हति। आत्मनि भोक्तृत्वम् अपि नास्ति, आत्मनि अधिकारोऽपि नास्ति। मनुष्यत्वादयः मनुष्यत्वादीनि अधिकारित्वप्रयोजकानि आत्मनि न संभवन्ति। तस्मादपि आत्मनः कर्म न संभवति, परमार्थतः असंभवात्। कर्तृन्वयादीनाम् आत्मनि परमार्थतः असंभवात्। कल्पितानि कर्तृत्वादीनि आत्मनि संभवन्ति, परमार्थतः न संभवन्ति। तस्मात् अनाद्यविद्यावशात् देहेन्द्रियादौ अहं ममेति मिथ्याभिमानवतः एव कर्माधिकारः। तादृशः कर्माधिकारः मंत्रेण प्रदर्श्यते। कुर्वन्नेवेह इत्यादि मंत्रेण प्रदर्श्यते इति फलितम् इत्याह। एतत् फलितम् इत्याह यस्मादित्यादिना। अग्रे पठामः। मूले यच्चोक्तं विरहय्य इति तदपि न सम्यगेव अस्मिन् ग्रन्थे न सम्यगेव इत्यस्ति। नः सम्यगेव इति पाठः साधीयानिति भाति। नः इत्युक्ते अस्माकं नः। अत्र विसर्गरहितः पाठः दृश्यते, किन्तु विसर्गयुतः पाठः साधीयानिति प्रतीयते। क्वचित् तथा पाठो वर्तते। पूर्वं 19तमे श्लोके उक्तमासीत् किं विरहय्य क्रियां नैव संहन्यन्ते पदान्यपि न समस्त्यपदं वाक्यं यत्स्यात् ज्ञानविधायकं वाक्यं नास्ति। इत्युक्ते शास्त्रेषु क्वचित् सिद्धवस्तु प्रतिपादकं वाक्यं
स्वातन्त्र्येण न भवितुमर्हति इत्यभिप्रायः। कुतः इति चेत् क्रियां विरहय्य वाक्यानि न संहन्यन्ते। वाक्ये यानि पदानि सन्ति तेषाम् अन्वयः केनचित् क्रियापदेन एव भवति। यथा रामो वनं गच्छति इत्यस्मिन् वाक्ये रामः इति कर्तृकारकं वर्तते, वनम् इति कर्मकारकं वर्तते। तयोः उभयोरपि सम्बन्धः गच्छति इत्यनेन क्रियापदेन एव भवितुमर्हति। यदि क्रियापदं नास्ति चेत् वाक्येषु वर्तमानानां पदानां परस्परं सम्बन्धः एव न सिद्ध्यति। रामः वनम् इत्युक्ते तत्र पदानां सम्बन्धः कथं सिद्ध्यति? न सिद्ध्यत्येव। तस्मात् वाक्ये क्रियापदम् अपेक्षते। क्रियापदेन सह एव वाक्ये वर्तमानानि अन्यानि पदानि सम्बध्यन्ते। सम्बध्य च स्वीयं स्वीयम् अर्थम् उपस्थापयन्ति। तस्मात् सर्वमपि वाक्यं क्रियाबोधकं भवति, क्रियायाः एव विधायकं भवति। एवं सति क्रियारहितं विक्रियारहितं सिद्धवस्तुबोधकं किञ्चिद्वाक्यं शास्त्रेण सम्भवति इति पूर्वपक्षिणः अभिप्रायः आसीत्। तत्र पूर्वपक्षिणां वचने किञ्चिदस्माभिरङ्गीक्रियते। अत्र तदेवोच्यते तदपि नः सम्यगेव इति। वाक्ये क्रियापदम् अपेक्ष्यते इत्येतदस्माभिरङ्गीक्रियते। यत्किमपि वाक्यं भवेत् तत्र किञ्चित् क्रियापदं स्यात्, एतदङ्गीक्रियते। किन्तु अनेन सिद्धवस्तुप्रतिपादकं वाक्यं नास्ति इति वक्तुं न शक्यते। कुतः? क्रियापदयुक्तम् अपि वाक्यं कदाचित् सिद्धवस्तुप्रतिपादकं भवितुमर्हति। यथा किञ्चिदस्ति इति उच्यते चेत् नद्यां जलम् अस्ति इत्युच्यते चेत् तत्र अस्ति इति क्रियापदं प्रयुज्यते। किन्तु इदं वाक्यम् अस्ति इति क्रियापदयुक्तमिदं वाक्यं न किञ्चित् कार्यं विदधाति, न किञ्चित् कर्म विदधाति, किञ्चित् कर्तव्यम् इति न विवक्ष्यते तेन। किं तर्हि? नद्यां जलम् अस्ति इति सिद्धवस्तुबोधकमेव भवति इदं वाक्यं। तत्र जलम् आनेयम् इति वा जलं पातव्यमिति वा काचित् क्रिया न विधीयते अनेन वाक्येन। एवं सति क्रियापदसहितं चेदपि वाक्यं तत् सिद्धवस्तुबोधकं भवितुमर्हति इत्यस्माकम् अभिप्रायः। तदेवोच्यते तथापि तु न या काचित् क्रिया यत्र क्वच अध्याहरणीया
किन्तु या यत्र अभिप्रेतसम्बन्धं घटयितुं शक्नोति आकाङ्क्षां वा वाक्यस्य पूरयति सा एव अध्याहरणीया। क्रियापदं वाक्येषु अपेक्षितं, किन्तु तथापि तु या काचित् क्रिया यत्र क्वच न अध्याहरणीया। नद्यां जलम् अस्ति इति अध्याह्रियते चेत् पर्याप्तं। तत्र नद्यां जलम् अन्यत् किञ्चित् क्रियापदं तत्र अध्याह्रियते। नद्यां जलं भोक्तव्यम् इति वा, तत्र अनपेक्षितं किञ्चित् क्रियापदं तत्र अध्याहर्तुं न शक्यते। किन्तु या यत्र अभिप्रेतसम्बन्धं घटयितुं शक्नोति, या क्रिया यत्र इत्युक्ते यस्मिन् वाक्ये अभिप्रेतं सम्बन्धं घटयितुं शक्नोति, अभिप्रेतं सम्बन्धं घटयित्वा अभिप्रेतम् अर्थं बोधयितुं शक्नोति, आकाङ्क्षा वा वाक्यस्य पूरयति। वाक्ये काचित् आकाङ्क्षा स्यात्। यदि किञ्चित् पदं नास्ति वाक्ये तदा आकाङ्क्षा भवेत्। यथा अहं जलं पिबति इति वदामि चेत् भवद्भिः पृच्छ्येत कः जलं पिबति इति। केवलं जलं पिबति इत्युक्ते कश्चन पृच्छति कः जलं पिबति इति, तत्र कर्तुः आकाङ्क्षा भवति, कर्तृविषये आकाङ्क्षा जायते। अथवा बालकः जलम् इत्युच्यते मया, बालको जलम् इति केवलमुच्यते चेत् जलं किं करोति इति क्रियायाः आकाङ्क्षा भवति। एवं कस्मिंश्चित् वाक्ये यदा कारकबोधकानि पदानि प्रयुज्यन्ते तदा क्रियायाः आकाङ्क्षा भवति। एतानि कारकबोधकानि पदानि सन्ति, तत्र क्रिया कीदृशी क्रिया इति क्रियाविषये आकाङ्क्षा भवति। तदा या क्रिया वाक्यस्य आकाङ्क्षां पूरयति, इत्युक्ते यत् क्रियापदं वाक्यस्य आकाङ्क्षां पूरयति सा एव अध्याहरणीया। इत्युक्ते तादृशम् एव क्रियापदम् अध्याहरणीयं भवति। न तु असम्बद्धं किञ्चित् क्रियापदम्, असम्बद्धं वा अविवक्षितं वा किञ्चित् क्रियापदं वाक्ये अध्याहर्तुं न शक्यते। एवं विशिष्टा च क्रिया अस्माभिरभ्युपगता एव। एवं विशिष्टा क्रिया इत्युक्ते या क्रिया वेदान्तेषु वेदान्तवाक्येषु विवक्षितम् अर्थं बोधयति, घटयति, तादृशं क्रियापदं तु अस्माभिरङ्गीक्रियते एव। कीदृशं क्रियापदम् इत्युक्ते अस्ति, असि, अस्मि, तत्त्वम् असि इत्यस्ति। तत्र असि इति क्रियापदं वर्तते खलु। अहं ब्रह्म अस्मि इत्युच्यते चेत् अस्मि इति क्रियापदं। तादृशं क्रियापदम् अस्माभिरभ्युपगम्यते एव। सा तु उपादिच्छितवाक्यार्थाविरोधिनी एव। अत्र दोषो वर्तते अस्मिन् पुस्तके, वाक्यार्थविरोधिनी इति अत्र वर्तते। वाक्यार्थाविरोधिनी
तत्र दीर्घः अपेक्षितः। सा तु उपादिच्छितवाक्यार्थ अविरोधिनी एव। यह वाक्यार्थः उपादिच्छितो भवति इत्युक्ते यह वाक्यार्थः विवक्षितः जीवात्मैक्यरूपः अद्वैतरूपः यह वाक्यार्थः तात्पर्यलिंगैः अवगम्यते, तादृशस्य वाक्यार्थस्य अविरोधिनी क्रिया अस्माभिरभ्युपगम्यते। अविरोधिनी क्रिया कीदृशी इति चेत् अस्ति, अस्मि इत्यादीनि क्रियापदानि। न अभूतार्थप्रादुर्भावफला इति। या क्रिया अभूतार्थप्रादुर्भावफला भवति तादृशी क्रिया अस्माभिर्वेदान्तेन नाङ्गीक्रियते। यदि त्वं ब्रह्म भविष्यसि इत्युच्यते चेत्, अथवा त्वं ब्रह्म गमिष्यसि, त्वया ब्रह्म गन्तव्यम् इति चेत् किं भवति? यद् अभूतार्थं भवति, यः अभूतार्थो भवति इत्युक्ते यः अर्थः इदानीं नास्ति, तादृशः अर्थः अग्रे प्राप्यते, अनया क्रियया अग्रे प्राप्यते। ईदृशी क्रिया अस्माभिर्नाभ्युपगम्यते। यया क्रियया इदानीम् अविद्यमानं किञ्चित् फलं प्राप्यते, तादृशी क्रिया वेदान्तेषु अस्माभिर्नाभ्युपेयते। यथा जुहोति, यजेत, एतेषु विधिषु यजेत इत्यादिषु या यागरूपा क्रिया उच्यते, तस्याः क्रियायाः फलम् इदानीं नास्ति, अग्रे तस्य फलं भविष्यति। किन्तु वेदान्ते अस्माभिः तादृशी क्रिया नावगम्यते। षड्भावविकाररहितात्मवस्तुनः निर्धूताशेषद्वैतानर्थस्य अपराधीनप्रकाशस्य विजिज्ञापयिषितत्वात्। कुतः अस्माभिः अभूतार्थप्रादुर्भावफला क्रिया नाभ्युपगम्यते इति चेत्, वेदान्तेषु विवक्षितम् अन्यदेव वर्तते। वेदान्तेषु विवक्षितं वस्तु कीदृशम् इति चेत् षड्भावविकाररहितात्मवस्तु। षड्भावविकाररहितं यद् आत्मवस्तु, तादृशम् आत्मवस्तु प्रतिपाद्यं वेदान्तस्य। तस्यैव विशेषणान्तराणि निर्धूताशेषद्वैतानर्थस्य। तस्मिन् आत्मनि आत्मवस्तुनि द्वैतरूपः अनर्थो नास्ति। द्वैतरूपादनर्थात् इदम् आत्मवस्तु मुक्तं भवति। निर्धूत अशेषद्वैतानर्थस्य। अशेषः निःशेषः द्वैतानर्थः अस्मान् निर्धूतो वर्तते इत्युक्ते निर्द्वैतं भवति इदम् आत्मवस्तु। तत्र द्वैतस्य लवलेशोऽपि नास्ति। अपराधीनप्रकाशस्य। इदम् आत्मवस्तु अपराधीनप्रकाशं भवति इत्युक्ते स्वयं ज्योतिर्भवति, स्वप्रकाशं भवति। ईदृशस्य आत्मतत्त्वस्य वेदान्तेषु विजिज्ञापयिषितत्वात्।
ईदृशम् आत्मतत्त्वम् एव वेदान्तेषु विवक्षितं भवति। तस्मात् असि अस्मि इत्यादि क्रियापदं स्वमहिमसिद्धार्थप्रतिपादनसमर्थम् अभ्युपगन्तव्यम्। स्वमहिमसिद्धार्थप्रतिपादनसमर्थम् ईदृशं क्रियापदम् असि अस्मि इत्यादि क्रियापदम् इदं क्रियापदं कीदृशं वस्तु प्रतिपादयति इति चेत् स्वतः सिद्धं वस्तु प्रतिपादयति, न तु किञ्चित् कार्यम् इति वदति। तादृशं क्रियापदम् अभ्युपगन्तव्यम्। न विपरीतार्थप्रतिपादनपरम् इति। विवक्षितार्थविपरीतार्थप्रतिपादनपरं क्रियापदम् अस्माभिर्नाङ्गीकार्यम्, न अध्याहार्यम्। तस्मात् यद्यपि अस्माभिः वाक्येषु क्रियापदम् अङ्गीक्रियते, तथापि भवदिष्टं कर्म वेदान्तेषु न सिद्ध्यति। तदेवोच्यते धावेदिति न दानार्थे पदं यद्वत् प्रयुज्यते एधीत्यादि तथा नेच्छेत् स्वतः सिद्धार्थवाचिनी। यद्वत् दानार्थे धावेत् इति पदं न प्रयुज्यते। श्रद्धया देयम् इति वाक्यं वर्तते। तत्र दानार्थकं क्रियापदं वर्तते देयम् इति। तत्र कश्चित् ब्रूते देयम् इति कुतः योज्यते इति कुतः वर्तते, देयम् इत्यस्य स्थाने धावेदिति कुतो नोच्यते इति कश्चन पृच्छति चेत् तत् समञ्जसं न भवति। यत्र दानार्थः विवक्षितः तत्र विवक्षितार्थाद् विपरीततया अन्यार्थप्रतिपादकं किञ्चित् पदं न संगच्छते। तदेवोच्यते दानार्थे धावेत् इति पदं न प्रयुज्यते। तथा स्वतः सिद्धार्थवाचिनी, स्वतः सिद्धं यद् ब्रह्म यदात्मवस्तु तद्विवक्षितं वेदान्तवाक्येषु तत्र अस्ति असि इति पदानि युज्यन्ते, किन्तु एधि इत्यादि पदं तत्र न इच्छेत्। तत्र तत्त्वम् एधि, एधि इत्युक्ते भव इति विधिः। इदानीं त्वं तत् नास्ति तत् नासि, किन्तु अग्रे किञ्चित् कार्यं किञ्चित् कर्म कृत्वा त्वं तद्ब्रह्म भव इति तत्र योजयितुं न शक्यते। ईदृशं योज्यते चेत् विवक्षितार्थो न सिद्ध्यति। कुतः? तत्र यद्विवक्षितं तत् स्वतः सिद्धं वर्तते, न तु साध्यं किञ्चित् विवक्षितं। तत्र स्वतः सिद्धम् अद्वितीयम् आत्मतत्त्वमेव तत्र विवक्षितम् इति कृत्वा तत्र एधि असि इत्यस्य स्थाने तत्त्वम् असि इत्यस्य स्थाने तत्त्वम् एधि इति योजयितुं न शक्यते। एधि इति योज्यते चेत् तस्य कोऽर्थः स्यात् इदानीं तत् नास्ति त्वं तत् नासि, किन्तु अग्रे किञ्चित् कर्म अनुष्ठाय त्वं तद् भविष्यसि, त्वया तद् भवितव्यम् इति विवक्षितं स्यात्। किन्तु
वेदान्तस्य तात्पर्ये विचार्यमाणे एधि इति इदं क्रियापदं विरुध्यते। तस्मात् यत् विवक्षितार्थं प्रतिपादयति विवक्षितार्थाविरोधि यत् क्रियापदं वर्तते तदस्माभिरङ्गीक्रियते। असि इति, तत्त्वम् असि अथवा अहं ब्रह्म अस्मि इति। तस्मात् क्रियापदं यद्यप्यस्माभिरङ्गीक्रियते तथापि कर्मणाङ्गीकार्यम् इत्यभिप्रायः। व्याख्यानेन सह अत्र व्याख्यानं पठामः। तदप्यसम्यगेवेति अयं भावः अस्य मूलस्य सम्बन्धग्रन्थस्य भावः इदानीमुच्यते। फलिता अमी रमणीयमिदं वचनम् इत्यादौ फलिता अमी एते फलिताः सन्ति। अमी वृक्षाः फलिताः, एते वृक्षाः फलिताः सन्ति। एतेषु फलानि उत्पन्नानि सन्ति इति कश्चिद् वदति चेत् तत्र कर्तव्यं किञ्चिन्न बोध्यते। यद्यपि तत्र क्रियापदं वर्तते, अत्र वस्तुतः क्रियापदं पृथक् नास्ति। फलिता अमी रमणीयमिदं वचनम् इत्यादौ अन्तरेणापि क्रियापदम्। ईदृशेषु वाक्येषु क्रियापदं नास्ति। फलिता अमी वाक्यम् एतावदेव, तत्र वस्तुतः क्रियापदं न अपेक्ष्यते। फलिताः इति क्रियापदं नास्ति, तदपि क्रियापदम् इत्यनेन तिङन्तं पदं विवक्षितं। तिङन्तं विना एव वाक्यं सम्भवति। प्रायः एकतिङ्वाक्यम् इति क्वचिदुच्यते, किन्तु तत् सर्वत्र तथा न भवति। क्वचित् तिङन्तं विना अपि वाक्यं भवितुमर्हति। इति कृत्वा फलिता अमी रमणीयमिदं वचनम् इत्यादौ अन्तरेणापि क्रियापदं वाक्यार्थप्रतीतेः। क्रियापदम् अन्तरेणापि वाक्यार्थः प्रतीयते। प्रतीतिः दृश्यते, प्रतीतेः दर्शनात्। वाक्यार्थप्रतीतिः लोके दृश्यते क्रियापदं विना अपि। तस्मात् न वाक्यार्थप्रतिपत्तौ क्रियापदं क्रियापदापेक्षा इति। वाक्यार्थप्रतिपत्तौ क्रियापदं न अपेक्षते। वस्तुतः अयमेव सिद्धान्तः, मुख्यः सिद्धान्तः अयमेव। क्वचित् क्रियापदं विनापि वाक्यं प्रयोक्तुं शक्यते इति। किन्तु कश्चन ब्रूते, कश्चन पूर्वपक्षी ब्रूते, तत्रापि पूर्वपक्षिणः इदं मतं क्रियापदं विना वाक्यार्थं न सिद्ध्यति इति। क्रियापदम् इत्युक्ते किञ्चित् तिङन्तम् अपेक्षितं। तिङन्तं पदं विना किमपि वाक्यं पूर्णं न भवति इति कस्यचित् अभिप्रायः। सः ब्रूते तत्रापि पश्य गच्छेति वा क्रियापदं प्रयोक्तव्यमेव, तन्न प्रयुज्यते। द्वारं विव्रियताम् इत्यर्थे द्वारम् इत्येव प्रयोगात् इत्याशङ्क्य। पूर्वपक्षी ब्रूते तत्रापि इत्युक्ते उदाहृतयोः वाक्ययोरपि
फलिता अमी रमणीयमिदं वचनम् इत्यत्रापि पश्य गच्छ इति वा क्रियापदं प्रयोक्तव्यमेव। रमणीयमिदं फलिता अमी पश्य इति किंचित् क्रियापदं प्रयोक्तव्यं भवति। यदि कश्चन अन्यं कञ्चित् ब्रूते फलिता अमी इति अभिनयेन वृक्षान् प्रदर्श्य कश्चन ब्रूते फलिता अमी इति, तत्र पश्य इति योजनीयं भवति। यद्यपि शब्दतः पश्य इति नोच्यते, तथापि अर्थतः तत्र पश्य इति विवक्षितं वर्तते। यदि कश्चन ब्रूते फलिता अमी इति अभिनयन् हस्तेन अभिनयं कृत्वा वदति, तदा तस्य विवक्षितः अर्थः कः इति चेत् अन्येन तद् द्रष्टव्यमिति। पश्य इति विवक्षितो वर्तते तत्र, किन्तु पश्य इति नोच्यते, मुखतः नोच्यते, किन्तु तत्र गम्यमानं क्रियापदं वर्तते इत्यभिप्रायः। गम्यमाना काचित् क्रिया तत्र अस्ति, शब्दं विना एव गम्यमाना काचित् क्रिया तत्र अस्ति, तस्मात् तादृशं क्रियापदं तत्र वस्तुतः योजनीयं भवति। तादृशं क्रियापदं संयोज्य एव वाक्यं पठनीयं भवति। क्रियापदं प्रयोक्तव्यमेव, तन्न प्रयुज्यते। तादृशं क्रियापदं क्वचित् न प्रयुज्यते। प्रयुज्यते इत्यनेन तादृशं क्रियापदं न अपेक्षितम् इति नार्थः। तादृशं क्रियापदं यद्यपि न प्रयुज्यते तथापि गम्यते इत्येव अर्थः। यः श्रोता वर्तते सः क्रियापदं संयोज्य वाक्यं पूरयति। क्रियापदं संयोज्य वाक्यं पूरयित्वा तस्य अर्थम् अभिजानाति। यथा द्वारं विव्रियताम् इत्यर्थे द्वारम् इत्येव प्रयोगात् कदाचिदुच्यते कश्चन बहिष्ठः प्रावारकस्य अन्तः प्रविशति। कथं प्रविशति इति चेत् द्वारम् उद्घाट्य प्रविशति। तं कश्चित् प्रावारके वर्तमानः अन्यः ब्रूते द्वारम् इति, द्वारं प्रदर्श्य ब्रूते द्वारम् इति। अनेन किम् अवगम्यते इति चेत् त्वया द्वारम् उद्घाटितं वर्तते अन्तरागमनसमये, तद्द्वारं पिधेहि, पिधातव्यं, पिधेहि इति अर्थः अस्माभिः अवगम्यते। यद्यपि क्रियापदं न प्रयुज्यते तथापि तत्र क्रियापदम् अस्माभिरवगन्तुं शक्यते। तस्मात् द्वारं विव्रियतां न पिधेहि इति मया उक्तः दृष्टान्तः। यदि उद्घाटितं वर्तते तर्हि पिधेहि इति अवगन्तव्यं। यदि द्वारं पिहितं वर्तते, कश्चन द्वारं पिहितवान्, तदा द्वारम् इत्युच्यते चेत् तस्य कोऽर्थः द्वारं विव्रियताम् इति। द्वारस्य विवरणं करणीयम्, उद्घाटनं करणीयम् इति तस्यार्थः। द्वारं विव्रियताम् इत्यर्थे द्वारम् इत्येव प्रयोगात्। कदाचिदेवं प्रयुज्यते, द्वारम् इत्येव प्रयुज्यते, किन्तु तत्र विवक्षितं केवलं द्वारम् इति न, द्वारं विव्रियताम् इत्येव विवक्षितं। श्रोता विव्रियताम् इति पदं संयोज्य एव वाक्यम् अवगच्छति, वाक्यार्थम् अवगच्छति।
इति पूर्वपक्षिणा एवमुक्तम्। पूर्वपक्षिणः आशयः क्रियापदम् अवश्यं किञ्चित् वर्तते वाक्ये, कदाचित् तत् क्रियापदं प्रयुज्यते, कदाचित् न प्रयुज्यते, किन्तु क्रियापदम् अस्त्येव वाक्ये। क्रियापदरहितं किञ्चित् वाक्यं साधु न भवितुमर्हति। कञ्चिदर्थं बोधयितुं न क्षमं भवेत् इत्यभिप्रायः। इदानीं सिद्धान्तिना एतत् अभ्युपगम्यते। यद्यपि मुख्यः सिद्धान्तस्तथा नास्ति, तथापि अभ्युपेत्योच्यते। अस्तु, वयम् अङ्गीकुर्मः क्रियापदम् अपेक्षितं भवत्तुष्ट्यर्थं वयम् एतद् अङ्गीकुर्मः क्रियापदं वाक्ये अपेक्षितमिति। एवं चेदपि एवमपि दृश्यतां व्याख्याने एवमपि तत्तद्वाक्यार्थ प्रतिपत्त्युपयोगिक्रियाभिधायिनः एव पदस्य अध्याहरणीयत्वात्। यद्यपि क्रियापदम् अध्याहरणीयं, तथापि कीदृशं क्रियापदमध्याहरणीयम् इति चेत् तत्तद्वाक्यार्थ प्रतिपत्ति उपयोगिक्रियाभिधायिनः पदस्य। यादृशं पदं विवक्षितार्थस्य प्रतिपादने उपयोगि भवति, तादृशं क्रियापदम् अध्याहार्यम्। प्रवर्तकक्रियापदम् एव अध्याहरणीयम् इति नियन्तुम् अशक्यत्वात् सर्वेष्वपि वाक्येषु प्रवर्तकक्रियापदम् एव अध्याहरणीयम् इति नियमो नास्ति। क्रियापदं स्यात्, किन्तु तत् क्रियापदं प्रवर्तकम् इति नियमो नास्ति। यथा अमीवृक्षाः फलिताः सन्ति, तत्र सन्ति इति अध्याहार्यताम्। को दोषः? अमीवृक्षाः फलिताः सन्ति इति। अथवा मया पूर्वं कदाचित् ह्यः ग्रामे मया वृक्षाः दृष्टाः, ते वृक्षाः फलिताः सन्ति इति कश्चन ग्रामादन्यत्र आगत्य ब्रूते। तत्रापि यद्यपि क्रियापदं प्रयुज्यते, तथापि प्रवर्तकं क्रियापदं न उपयुज्यते। तादृशः नियमः नास्ति। प्रवर्तकक्रियापदम् एव सर्वत्राध्याहरणीयम् इति नियमो नास्ति। तस्मात् वेदान्तवाक्ये असि अस्मि इति क्रियापदस्य अभ्युपगतत्वात् वेदान्तेषु अपि क्रियापदमस्माभिरभ्युपगम्यते। असि अस्मि इत्यादीनि क्रियापदानि। तस्मान्न कश्चिद्दोषः इत्याह। तस्मात् अस्माकं मते कोऽपि दोषो नास्ति इत्याह। तथापि तु इति नाभूतेति न अभूत न अभूतार्थप्रादुर्भावफला इति। तत्र व्याख्यानम् उत्पत्तिविकृत्यादिफला एव न भवन्ति इति यावत्। उत्पत्तिविकृत्यादिफलाः एव न भवन्ति। तानि क्रियापदानि, वेदान्ते प्रयुज्यमानानि क्रियापदानि फलानि न भवन्ति। किञ्चित् उत्पाद्यतां, कश्चित् विकारः प्रापणीयः, एतादृशानि क्रियापदानि न अध्याह्रियन्ते। तत्र हेतुमाह कुतः
तादृशानि क्रियापदानि कुतो नाध्याह्रियन्ते इति चेत् अत्र विवक्षितं यद्वर्तते तत् षड्भावविकाररहितम् आत्मवस्तु। तत्र किञ्चित् प्राप्तव्यं नास्ति, किञ्चित् विकार्यं नास्ति। तस्मात् प्रवर्तकं किञ्चित् प्रवर्तकं किञ्चित् क्रियापदं तत्र नाभ्युपगन्तुं शक्यते। अपि च व्याख्याने अनर्थनिवृत्त्यर्थमपि न क्रियाध्याहारापेक्षा इत्याह। न केवलम् अर्थस्य प्राप्त्यर्थं क्रियायाः अध्याहारो न सम्भवति, अपि तु अनर्थनिवृत्त्यर्थम् अपि क्रियाध्याहारः न अपेक्ष्यते। ब्रह्म सिद्धं वर्तते, किन्तु ब्रह्मणि अनर्थनिवृत्त्यर्थं क्रिया अपेक्ष्यते, तदर्थं क्रियापदं प्रयुज्यताम् इत्यपि न वक्तुं शक्यते। कुतः इति चेत् निर्धूताशेषद्वैतानर्थस्य इति। ब्रह्मणि अनर्थः एव नास्ति, तर्हि तन्निवृत्त्यर्थं क्रिया नापेक्षते एव। तत्र प्रतीत्यर्थम् अपेक्षताम् इत्यत आह। तदा पूर्वपक्षी ब्रूयात् अर्थस्य प्राप्त्यर्थं वा अनर्थस्य निवृत्त्यर्थं वा क्रिया नापेक्षताम्, किन्तु तस्य ब्रह्मणः प्रतीत्यर्थं क्रिया अपेक्षताम्। एतद् ब्रह्म त्वया साक्षात् कार्यं किञ्चिदनुष्ठानं कृत्वा ईदृशं ब्रह्मतत्त्वं त्वया साक्षात् कार्यम् इति क्रिया स्यात्। तदर्थं क्रियापदं विधीयतां, क्रियापदम् अध्याह्रियताम् इति चेत् आह अपराधीनप्रकाशस्य इति। तस्य प्रतीत्यर्थम् अपि क्रिया नापेक्षते। कुतः? तत् स्वतः सिद्धं भवति, स्वप्रकाशं भवति। उक्तमेवार्थं दृष्टान्तेनोपपादयति। श्लोके इममेव अर्थं दृष्टान्तेन उपपादयति। धावेदिति न दानार्थे पदं यद्वत् प्रयुज्यते एधीत्यादि तथा नेच्छेत् स्वतः सिद्धार्थवाचिनि इति। व्याख्यानं हिरण्यं दद्यात् इत्यस्मिन्नर्थे हिरण्यं दद्यात् इति कश्चित् विधिर्वर्तते। हिरण्यं दद्यादित्युक्ते देहि, दीयताम् इत्यर्थः। इत्यस्मिन्नर्थे हिरण्यं धावेत् इति अन्यत् क्रियापदं न प्रयोक्तुं शक्यते। यत्र एकं क्रियापदम् अपेक्षितं विवक्षितार्थस्य अभिधायकम् एकं क्रियापदं यत्र अपेक्षितं तत्र अन्यत् क्रियापदं योजयितुं न शक्यते। हिरण्यं धावेदिति क्रियापदं योजयितुं शक्यते वा इत्युक्ते क्रियापदम् अपेक्षितमित्युक्ते यत्किञ्चित् क्रियापदं योजयितुं न शक्यते। तत्र यः विवक्षितः अर्थः तस्य प्रतिपादकम् एव क्रियापदं तत्र योजनीयं भवति। इत्ययोग्यत्वात् यथा न प्रयुज्यते। हिरण्यं धावेदित्यत्र अयोग्यता वर्तते। हिरण्यम् इत्यस्य धावेदित्यनेन सह योग्यता नास्ति। तथा एधि इत्यादि पदं वृद्ध्यादिविकाररहितात्मवस्तुप्रतिपादकवाक्येन प्रयोक्तव्यम् इत्यर्थः।
एधि एधि इत्युक्ते भव इत्यर्थः। तत्त्वम् एधि असधातुः लोट् मध्यमपुरुषैकवचनम्। त्वं ब्रह्म भव इति वक्तुं न शक्यते। कुतः? ब्रह्मणि विकारो नास्ति, निर्विकारं ब्रह्म। तस्मात् कश्चित् ब्रह्म भवितुं नार्हति, अपि च ब्रह्म किञ्चित् भवितुं नार्हति। परिणामद्वारा विकारद्वारा किञ्चित् अवस्थान्तरं प्राप्तुं नार्हति ब्रह्म। तस्मात् तत्र एधि इत्यस्य पदस्य योग्यता नास्ति। तस्मात् तत्र क्रियापदम् अस्माभिर्योज्यते, किन्तु कीदृशं क्रियापदं यद्विवक्षितार्थं प्रतिपादयति तादृशं क्रियापदम् अस्ति, असि इत्यादि। तस्मात् क्रियापदम् अपेक्षितं वाक्येषु इति अभ्युपगमे सत्यपि अस्माकं मते कश्चित् दोषो नास्ति। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।